यत्कृपातमहं वन्दे परमानंद माधवम। समुपस्थितेभ्यः सर्वेभ्यः मे प्रणामाः। अत्र मातृकल्पा डबल आवाज आ रही है, दोहरी आवाज आ रही है। म्यूट कर दे रहा है, बाकी लोग म्यूट कर दीजिए। चलें? हाँ आ रही है सर। हाँ, अब आप लोग म्यूट कर लीजिएगा सभी लोग। अत्र समुपस्थितेभ्यः सर्वेभ्यः मे प्रणामाः। अत्र मातृकल्पा दीक्षित पुष्पा महाशया समुपस्थिता वर्तते, अतः तस्याः चरणकमलेषु मे अनन्ताः प्रणामाः। गद्दिने अस्माभिः प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा इति सूत्रे कथम समासः कश्च विग्रहः एतत् सर्वम् अधीतम्। इदानीं समासस्वरूपं विज्ञातम्। इदानीं मात्र शब्दस्य कथम योगः इति सर्वादौ पठ्यते। यतो हि प्रौढ़ मनोरमा ग्रंथे सर्वादौ तस्य विचारः कृतः वर्तते। यतो हि एकः न्यायः वर्तते, द्वन्द्वादौ द्वन्द्व मध्ये द्वन्द्वान्ते च श्रूयमाणं पदं प्रत्येकम् अभिसंबध्यते। एवंच द्वन्द्वस्य अन्ते मध्ये आदौ वा श्रूयमाणं पदं प्रत्येकम् अभिसंबध्यते। ए भाई बीच में मत बोलिए, आप लोग बीच में मत बोलिए। कौन बोल रहा है? नहीं, सबको म्यूट करना पड़ जाता है गुरुजी, दिक्कत हो जाता है। क्या हुआ? चलिए गुरुजी, बोलिए बोलिए बोलिए। बहुत सारी आवाज करिए, सबको बहुत सारी आवाजें सुनाई पड़ रही है। म्यूट कर दीजिए वहां से। ऐसा करेंगे गड़बड़ हो जाएगा सब करना। म्यूट करिए वहीं से। जो अब आएगा तभी बोलिए, जब मेरी आवाज ना आए तब बोलिए। अब बाकी चलिए बोलिए। अतः प्रातिपदिकार्थ लिंग परिमाण वचन एतावत् पर्यन्तम द्वन्द्व समास स्वरूपम। अस्य अन्ते श्रूयमाणस्य पदस्य प्रत्येकम् अन्वयः। प्रत्येकम् अन्वयः इत्यस्य अभिप्रायः वर्तते, द्वन्द्व घटकानि यावन्ति पदानि सन्ति तैः पदैः साकम् अन्ते श्रूयमाणस्य पदस्य अन्वयः। प्रकृते किं क्रियते? द्वन्द्वान्ते श्रूयमाणस्य मात्र पदस्य द्वन्द्व घटकीभूतैः प्रत्येकं पदैः साकम् अन्वयः यदा क्रियते तदा प्रातिपदिकार्थ मात्रे प्रथमा, लिंग मात्रे प्रथमा, परिमाण मात्रे प्रथमा, वचन मात्रे च प्रथमा इत्यर्थो भवति। अत्र सूत्रे चत्वारः अंशा जायन्ते, किन्तु अत्र न्याय विषये किंचित विचारणीयम्। सामान्यतः विजेंद्र जी गुरुजी, आप कंट्रोल नहीं करते भाई, आप क्यों आवाज आ रही है? गुरुजी जैसे जुड़ता है कोई तो उसका अनम्यूट होता है। मैं तो पूरा कर दूंगा तो आपका ही बंद हो जाएगा। हाँ नहीं, अब ध्यान रखिए ये आपका बंद हो जाएगा। ये है ना, मैं सबका कर सकता हूँ। कल से 3 बजे के बाद किसी को अलाउ मत करिएगा। जो 3 बजे तक आ गया उसके बाद बिल्कुल बंद कर दीजिए, क्योंकि हम लोगों को प्रदर्शन नहीं करना है, पाठ करना है। ठीक है, ये ध्यान रखिए हमेशा। हमारा उद्देश्य कोई ये नहीं है, हम लोग बस सीखने के लिए पढ़ा रहे हैं, खुद सीखने के लिए। ठीक है, इस चीज को ध्यान रखिए। हाँ, अतः अत्र द्वन्द्वान्ते श्रूयमाणस्य मात्र पदस्य प्रत्येकम अन्वयः इति उच्यते, किंतु अत्र किंचित विचारणीयम्। अस्मिन् न्याये द्वन्द्वान्ते इति उक्तम्। अंत शब्दः यदि अवयववाची गृह्यते तदा पश्यन्तु एकवारं प्रातिपदिकार्थ लिंग परिमाण वचन एतावत् पर्यन्तम् अस्माकं द्वन्द्व समासः। अस्य अन्तावयवः वचन शब्दः न तु मात्र शब्दः। अन्वयस्तावत्तु मात्र शब्दस्य कर्तव्यः अस्ति। अतः अत्र द्वन्द्वान्ते इत्यत्र अन्त पदस्य न अन्तावयवः अर्थः, अपितु अन्तावयव समीपे इत्यर्थः।
एवंच प्रकृते द्वंद्वः प्रातिपदिकार्थ लिंग परिमाण वचन एतावत् पर्यन्तम् अस्य अन्तावयवः वचन शब्दः तस्य प्रत्येकं साकम् अन्वयः नास्ति अपितु तत्सूर्यमाणे तत्समीपे सूर्यमाणं यत् पदं मात्र इति पदं तस्य प्रत्येकम् अन्वयः वर्तते। एवमेव सर्वत्र द्वन्द्वादौ इत्यत्र आदिपदम् आदि समीपे लाक्षणिकम्। यथा अस्य उदाहरणं तुल्यास्य प्रयत्नं सवर्णमिति। अत्र आस्यञ्च प्रयत्नश्च इति आस्य प्रयत्नौ। अत्र द्वन्द्वस्य स्वरूपम् आस्य प्रयत्न पर्यन्तम् आस्य प्रयत्नौ इति द्वन्द्वः। तस्य आद्यवयवः आस्य शब्दः न तु तुल्य शब्दः, किन्तु यः आद्यवयवः आस्य शब्दः तस्य समीपे सूर्यमाणं पदं तुल्य इति पदं तस्य तुल्य पदस्य प्रत्येकम् अन्वयः भवति। अतः अन्तस्य उदाहरणानि बहूनि प्राप्यन्ते। आदेः अपि उदाहरणानि व्याकरणशास्त्रे बहूनि प्राप्यन्ते। यथा तुल्यास्य प्रयत्नं सवर्णम् अधिसिंहस्थासां कर्म इत्यादीनि सर्वाणि आदेः उदाहरणानि सन्ति। मध्यस्य उदाहरणानि तु अल्पानि सन्ति, क्वचित् क्वचित् प्राप्यते। यथा गुरुमुखादस्माभिः श्रुतं वर्तते। एकं भवादि प्रकरणे वार्तिकं पठ्यते अन्तः शब्दस्याङ्की विधिरत्वेषु उपसर्गत्वं वाच्यम्। अंकी विधिरत्वेषु अत्र द्वन्द्वे मध्ये विद्यमानस्य विधि शब्दस्य प्रत्येकं पदैः साकम् अन्वयः। एवंच अंग विधौ की विधौ णत्व विधौ च अन्तः शब्दस्य उपसर्गत्वं वाच्यम् इति वार्तिकार्थः। अतएव अंतर्भवाणि इत्यत्र णत्वम्, अंतर्धा इत्यत्र अंग प्रत्ययः, अंतर्धि इत्यत्र की प्रत्ययः। एवंच अंग की विधिरत्वेषु इत्यत्र मध्ये विद्यमानस्य विधि शब्दस्य प्रत्येकम् अन्वयः। एवंच द्वन्द्वान्ते इत्यस्य उदाहरणं प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा आद्यन्तौ टकितौ इत्यादीनि। आदेः उदाहरणं तुल्यास्य प्रयत्नं सवर्णम् अधिसिंहस्थासां कर्म। मध्यस्य उदाहरणं तावत् अत्र मध्यस्य उदाहरणम् अन्तः शब्दस्याङ्की विधिरत्वेषु उपसर्गत्वं वाच्यम् इति वार्तिकम्। किन्तु अत्र किञ्चित् विचारणीयम्। वस्तुतः अत्र मनोरमायां लिख्यते यथा सिद्धांत कौमुद्यां वर्तते मात्र शब्दस्य प्रत्येकम् योगः, अर्थात प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे इति पदे द्वन्द्वान्ते अर्थात द्वन्द्वान्त समीपे सूर्यमाणं यत् मात्र पदं तस्य मात्र पदस्य द्वन्द्व घटकैः प्रत्येकं पदैः साकम् अन्वयः। एवं अस्माभिः चालू कर दी। एवं अस्माभिः अन्वयः क्रियते। लिखितमपि कौमुद्यां मात्र शब्दस्य प्रत्येकं योगः। किन्तु भवन्तः सर्वे वैयाकरणाः भवन्तः जानन्ति एव अन्वयस्तावत् पदानां परस्परं न भवति। अन्वयस्तु अर्थस्य अर्थेन साकं भवति। यथा राज्ञः पुरुषः इत्यत्र एकं पदं राज्ञः इति पदं, द्वितीयं पदं पुरुषः इति पदम्, अनयोः पदयोः परस्परं स्वस्वामी भाव संबंधः नास्ति। अपितु राज्ञः इति पदेन उपस्थापितः अथवा न्याय दृष्ट्या उक्तं चेत् तदा राजन इति पदेन राजन इति प्रातिपदिकेन उपस्थापितः जह राजपदार्थः तस्य राजपदार्थस्य पुरुष पदेन उपस्थापिते पुरुष पदार्थे स्वस्वामी भाव संबंधेन अन्वयो भवति।
न तु पदयोः परस्परं स्वस्वामी भावः। एकं पदम एकस्य पदस्य स्वामी अपरंच पदम अपरस्य पदस्य सेवकः इति नास्ति। अतः अन्ते इदं कथनीयं पदयोः परस्परम अन्वयः न अपितु पदार्थयोः परस्परम अन्वयः। अत्र तु लिख्यते मात्र शब्दस्य प्रत्येकम अन्वयः। अत्र मात्र शब्दस्य अन्वयः नास्ति अपितु मात्र शब्दार्थस्य अन्वयः। तदात्र यह यदुत्तरं सर्वैः ज्ञायते शब्दार्थयोस्तादात्म्यम्। वस्तुतः अत्र अन्वयः पदार्थयोः अस्ति, किंतु यह यह व्यवहारः अर्थे भवति स व्यवहारः पदेपि भवति। अतः अर्थानाम् अन्वयेपि पदयोः परस्परम अन्वयः इति व्यवहारः भाक्तव्यवहारः उच्यते। वैयाकरणे सर्वत्र उदाहरणमपि भवद्भिः ज्ञायते। रामेति द्व्यक्षरं नाम मानभंगः पिनाकिनः ओमिति एकाक्षरं ब्रह्म इत्यादीनि बहूनि उदाहरणानि अस्माभिः प्राप्यन्ते। तर्हि इदानीं मात्र शब्दस्य इति कथं लिखितम्? अत्र एके महान्तः वैयाकरणाः काश्याम् आसन् प्रातस्मरणीयाः रामप्रसाद त्रिपाठीचरणाः। तैः इत्थम् अस्य वर्णनं कृतं। मात्र शब्दस्य इत्यत्र मात्रं शब्दः इति मात्र शब्दः कर्मधारयो मास्तु। अत्र बहुव्रीहि अंगीक्रियता। मात्रं शब्दः यस्य सः मात्र शब्दः अर्थात मात्र शब्दार्थः। अत्र यथा पीतम अंबरम यस्य अत्र षष्ठ्यर्थः स्वस्वामी भावः वा अन्यः कश्चन संबंधः। चित्रा गावः अस्य चित्रगुः इत्यत्र षष्ठ्यर्थे समासः। षष्ठ्यर्थः स्वस्वामी भावः। तथैव मात्रं शब्दः यस्य इत्यत्र षष्ठ्यर्थः वाच्यवाचक भावः। एवंच मात्र शब्दस्य मात्रा भिन्न शब्द संबंधिनः अर्थस्य प्रत्येकम अन्वयः इति लभ्यते। अतः मात्र शब्दस्य इति कथनेन न हि शब्दस्य शब्देन साकं संबंधः इति उच्यते, अपितु बहुव्रीहि द्वारा मात्र पदार्थस्य द्वंद्व घटकी भूतैः यैः पदैः ये अर्थाः उपस्थापिताः तैः अर्थैः साकं मात्र पदार्थस्य अन्वयः प्रतिपाद्यते भट्टोजि दीक्षितेन। एवं वर्णनं तैः तस्मिन् काले कृतम् आसीत्। युक्तमपि प्रतिभाति। अथवा मात्र शब्दस्य इत्यत्र कर्मधारयः यदि क्रियते मात्रं शब्दः मात्र शब्दः तस्य अर्थात मात्र शब्दस्य प्रत्येकम् अन्वयः। तत्र मात्र शब्दस्य इत्यत्र तु न्याये तो सुनाई पड़ रहा है, ये बंद हो गया था। 10 मिनट रुक जाइए, लाइट आ जाएगी। हेलो, कौन बोल रहा है? सबका म्यूट करवा दीजिए गुरुदेव, कुछ डिस्टर्बेंस आता है। विजेंद्र जी म्यूट करिए अब सबका, किसी को मत जोड़िए। ठीक है, म्यूट कर दिया गुरुजी सबको। हाँ बिल्कुल म्यूट करिए। हाँ, किंतु अनम्यूट करिए गुरुजी आप अपना। गुरुजी आप अनम्यूट करिए जी। गुरुजी आप अनम्यूट करिए। गुरुजी आपको अनम्यूट हो गया। अनम्यूट करें, अब सही है गुरुजी, चलिए आप बोलिए। अब किसी को मत जोड़िएगा, सबको बंद कर दीजिए और कल से 3 बजे के बाद प्रवेश मत दीजिए बिल्कुल। यद्यपि अत्र मात्र शब्दस्य इत्यत्र बहुव्रीहिम् अंगीकृत्य मात्र पदार्थस्य प्रत्येकम् अन्वयः वर्णयितुं शक्यते, किंतु न्याये सूर्यमाण इति पदम् आगतम्। यथा द्वन्द्वान्ते द्वन्द्व मध्ये द्वन्द्वान्ते च सूर्यमाणं पदम्। अतः सूर्यमाणं पदम् इति उच्यमाने तु न्याये तत्र पदस्यैव ग्रहणम् अर्थस्य श्रवणं नास्ति, अपितु शब्दस्यैव श्रवणम्। अतः यदि अत्र मात्र शब्दस्य इत्यत्र कर्मधारयः तदा तु शब्दार्थयोस्तादात्म्यम् अंगीकृत्य अर्थस्य अन्वयेपि
शब्दस्यापि अन्वयः इति व्यवहारं कृत्वा मात्र शब्दस्य प्रत्येकं योगः इति वक्तुं शक्यते। अत्र लक्ष्मी टीकाकाराः सभापति सर्वोपाध्यायाः अन्ये च बहवः टीकाकाराः वदन्ति एतावत् न्यायस्वरूपं मास्तु, केवलं द्वन्द्वान्ते स्तूयमाणं पदं प्रत्येकम् अभिसंबध्यते एतावदेव पर्याप्तम्। अत्र अन्त शब्दः समीपवाची, सामीप्यञ्च द्वेधा दृश्यते, पूर्वकृतं परकृतं च सामीप्यम्। अतः द्वन्द्वस्य समीपे यत् पदम् अर्थात पूर्वत्वे सति सामीप्यं यत्र वर्तते अथवा द्वन्द्वस्य द्वन्द्वापेक्षया परत्वे सति सामीप्यं यत्र वर्तते तस्य पदस्य प्रत्येकम् अन्वयः एवं न्यायस्वरूपम्। उदाहरणं यथा प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा, अत्र द्वन्द्वः प्रातिपदिकार्थ लिंग परिमाण वचन पर्यन्तम्, तत्समीपे सूर्यमाणं पदं मात्रेति पदं तस्य पदस्य द्वन्द्व घटकैः प्रत्येकं पदैः साकम् अन्वयः। एवमेव आस्तुल्यास्य प्रयत्नमित्यत्र आस्य प्रयत्न इति द्वन्द्वः, तत्समीपे सूर्यमाणं पदं तुल्येति पदं तस्य प्रत्येकम् अन्वयः। एवञ्च न्यायः द्वन्द्वान्ते सूर्यमाणं पदं प्रत्येकम् अभिसंबध्यते एतावदेव अस्तु इति सर्वे टीकाकाराः वदन्ति। यद्यपि तुल्यास्य प्रयत्नं सवर्णं प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा आद्यन्तौ टकितौ अधिसिंहस्थासां कर्म इत्यादिषु स्थलेषु दोषाः न भवन्ति। किन्तु हाँ, तो तुल्यास्य प्रयत्नं सवर्ण में तुल्यौ तुल्यं च तुल्यश्च तुल्यौ इति एकशेषः प्रदर्शनीयो वा न वा? इदानीं तत् क्रियतां, तेन क्षतिर् नास्ति, पदं तु तुल्यमेव अस्ति तावदेव। अस्तु, तत्र किं जातम् इत्यस्य अभिप्रायः नास्ति। इदानीं तत्र द्वन्द्वः आस्य प्रयत्न इति, तत्समीपे सूर्यमाणं पदं तुल्य इति पदं, तुल्य पदे एक शेषः अस्ति वा एक शेषः नास्ति, उभयथापि पक्षः, वस्तुतः तत्र एक शेषः नास्ति इत्येव उच्यते। तत्र द्वित्व विशिष्टस्य वाचकः तुल्य शब्दः कथं तुल्यास्य प्रयत्नं सवर्णम् इत्यस्य परिष्कारे सर्वमुक्तमस्ति शास्त्रार्थ रत्नावल्यां। वस्तुतः एक शेषं विनैव तत्र तुल्य शब्दः प्रवर्तते इति उक्तम्। स विषयः तत्र द्रष्टव्यः। द्वन्द्व समीपे तुल्य इति पदमस्ति, तस्य प्रत्येकम् अन्वयः। किन्तु अस्मिन् काले अस्मिन् पक्षे मध्यस्य का गतिः? यदि भवता उच्यते द्वन्द्वान्ते स्तूयमाणं पदं प्रत्येकम् अभिसंबध्यते सामीप्यञ्च पूर्वकृतं परकृतं तर्हि मध्यस्य का गतिः? तस्य कृते तु कश्चन पन्थाः नैव प्रदर्शितः तैः टीकाकृतिभिः। तेषाम् आचार्य वैथी महोदयानाम् आशयः यदा द्वन्द्वः कृतः आस्यञ्च प्रयत्नश्च आस्य प्रयत्नौ तुल्यौ आस्य प्रयत्नौ इति विशिष्टेन तुल्यशब्दः अन्वयति चेत् पर्याप्तं, प्रत्येकम् अन्वयो नापेक्षते। नहीं, अन्वय पश्चात् तु प्रत्येकम् अन्वयः क्रियते एव। अतः द्वन्द्वे द्वन्द्व समासः विशिष्टे अन्वितश्चेत् अवयवार्थे एकदेशे नान्वीति इति नास्ति खलु। नहीं, अन्ते सर्व विषयः प्रतिपादितः आद्यन्तौ टकितौ इत्यत्र किमस्ति? पूर्वं तु समुदायस्य समुदाय अन्वयः, पश्चात् प्रत्येकान्वयः कथं भवति अयं विषयः अन्यः। इदानीं तत्र अन्वयः कथम् अस्ति इति अग्रे विचारयामः, किन्तु प्रत्येकान्वयः भवति। अन्यथा किं भवेत्? तत्र प्रातिपदिकार्थ लिंग परिमाण वचन समूहे प्रथमा एवमस्ति। किम् अर्थस्तु भवता प्रतिपादनीयः प्रातिपदिकार्थ मात्रे प्रथमा लिंग मात्रे प्रथमा, सब विषयः अन्यः विचार्यते। इदानीं तु भवद्भिः प्रश्नः अन्ते कर्तव्यः, यदा अर्धहोरा भवति तदा मध्ये व्यवधानं भवति यथा आज्ञा। अतः मध्यस्य किम् उदाहरणम् इति चेत् तदा उदाहरणं नास्ति। यतो हि द्वन्द्वान्ते स्तूयमाणं प्रत्येकम् अभिसंबध्यते एतावदेव इदानीं न्यायस्वरूपम्। मया चिन्तितं, यद्यपि टीकायां क्वचित् किमपि न लिखितं, तत्र अन्तः शब्दस्याङ्की विधिरत्वेषु उपसर्गत्वं वाच्यम्
अत्र मध्यस्य कृते यत्नः नैव कार्यः तत्र समासः एवं क्रियताम् अंच की विधिश्च णत्वञ्च इति अंकी विधिणत्वानि तेषु अंकी विधिणत्वेषु तत्र कर्तव्ये इति पदस्य अध्याहारः एवंच अंगीकर्तव्ये की विधौ कर्तव्ये णत्वे च कर्तव्ये अंतः शब्दस्य उपसर्गत्वं वाच्यम् एतावता एव तत्र अर्थसंगतिः विधि शब्दस्य प्रत्येकम् अन्वयस्य आवश्यकता नास्ति इति मम भाति भवद्भिरपि अत्र किंचित विचारणीयम् यतो हि टीकाकृतिभिः तत्र किमपि नोक्तम् प्रायेण यावत्यः टीका अस्माभिः अवलोकिता तत्र द्वन्द्वान्ते सूर्यमाणं पदम् इति यदा न्यासः तस्मिन् न्यासे मध्यस्य का गतिः इति चिन्ता तैः नैव कृता किंच अन्योपि तत्र क्लेशः विधि शब्दः कथं मध्ये निक्षेपणीयः इयमपि चिन्ता भवति अतः तत्र एवमेव अन्वयः क्रियताम् अंगीकर्तव्ये कि विधौ कर्तव्ये णत्वे च कर्तव्ये अंतः शब्दस्य उपसर्गत्वं वाच्यम् एवं प्रकारेण अन्वयः क्रियते चेत् तदा मध्यस्य कृते आवश्यकता नास्ति किंतु अत्र द्राविड गुरुचरणाः गीतायां किंचित पद्यं वदन्ति तत्पद्य विषये स्वः चर्चां कुर्मः मध्ये किंचित पदम् आगच्छति अमुं न्यायं विना तस्य पदस्य कथं संगतिः इति स्वः विचारयामः इदानीं तर्हि न्यायस्वरूपं जातं द्वन्द्वान्ते स्तूयमाणं पदं प्रत्येकम् अभिसंबध्यते प्रकृते संघटते कुतः प्रातिपदिकार्थ लिंग परिमाण वचन एतावत् पर्यन्तं द्वन्द्वः तदपेक्षया परत्वे सति सामीप्यं मात्र इति पदे वर्तते अतः मात्रे इति पदस्य द्वन्द्व घटकैः प्रत्येकं पदैः साकम् अन्वयः जायते अतः प्रातिपदिकार्थ मात्रे लिंग मात्रे परिमाण मात्रे वचन मात्रे च प्रथमा इति सूत्रार्थः फलति पुनः अत्र एकः अन्योपि विषयः केवलं ज्ञानं तु भवतामस्ति सर्वेषामस्ति चिन्ता नास्ति अत्र पश्यन्तु किमस्ति मात्र शब्दस्य प्रत्येकम् अन्वयः अर्थात मात्र पदार्थस्य प्रत्येकम् अन्वयः वस्तु स्थितिरेवं नास्ति वस्तुतः द्वन्द्व घटकानि यावन्ति पदानि तेषां पदानां जे अर्थाः सन्ति तेषां अर्थानां मात्र पदार्थे अन्वयः भवति न तु मात्र पदार्थस्य एषु अन्वयः यद्यपि राज्ञः पुरुषः इत्यत्र पृच्छामः कस्य पदार्थस्य कुत्र अन्वयः तदा अस्माभिः उच्यते राज पदार्थस्य पुरुष पदार्थे अन्वयः तदवत् तत्रापि प्रातिपदिकार्थ पदार्थस्य लिंग पदार्थस्य परिमाण पदार्थस्य वचन पदार्थस्य च मात्र पदार्थैक देशे भेदे अन्वयः भवति आहत्य इदानीं किं वक्तव्यं मात्र पदार्थस्य अत्र अन्वयो नास्ति एतेषां मात्र पदार्थे अन्वयः यथा राज्ञः पुरुषः इत्यत्र राज पदार्थस्य पुरुष पदार्थे यदा अन्वयः विवक्षितः तदा राज्ञः पुरुषः इति प्रयोगः पुरुष पदार्थस्य राज पदार्थे अन्वयः विवक्षितः तदा पुरुषस्य राजा इति प्रयोगः अतः किन्तु एतत् सत्यं राज पदार्थस्य पुरुष पदार्थे अन्वयः जातश्चेत् तर्हि पुरुष पदार्थस्यापि राज पदार्थेन साकम् अन्वयः अस्त्येव अतः पुरुषस्य राज पदार्थे अन्वयः इति व्यवहार रूपेण व्यवहारे वक्तुं शक्यते तथैव प्रकृते वस्तुतः अत्र किं भवति प्रातिपदिकार्थस्य मात्र पदार्थे अन्वयः लिंग पदार्थस्य मात्र पदार्थे अन्वयः परिमाण पदार्थस्य मात्र पदार्थे अन्वयः वचन पदार्थस्य मात्र पदार्थे अन्वयः न तु मात्र पदार्थस्य एषु अन्वयः किंतु यदि एतेषां तत्र अन्वयः अतः मात्र पदार्थस्यापि एषु अन्वयः अस्त्येव इति व्यवहार रूपेण वक्तुं शक्यते परिष्कार काले कस्य कुत्र केन प्रकारेण अन्वयः सर्वं सुस्पष्टं भविष्यति परिष्कारः अपि मध्ये मध्ये यदा मूल ग्रन्थः समाप्यते
तदा परिष्कारोऽपि अस्माभिः पाठ्यते। एवं च इदम् आयातं मात्र शब्दस्य प्रत्येकम् अन्वयः। किन्तु अत्र एका जिज्ञासा भवति, परिभाषेन्दुशेखरे यावन्त्यपि परिभाषा वचनानि अस्माभिः दृश्यन्ते तत्र किंचित् प्रमाणं भवति, तत्र किंचित् ज्ञापकं भवति, काचित् युक्तिर्भवति, अथवा एवं भूता अपि परिभाषा सन्ति याः वाचनिक्याः परिभाषाः कथ्यन्ते। यद्यपि भूतिकाराः वदन्ति कापि तादृशी परिभाषा नास्ति यत्र ज्ञापक न्यायौ न स्तः, वाचनिकीति व्यवहारस्तु भाष्यकृता तस्यां परिभाषायां किंचित् ज्ञापकं कश्चन न्यायः नैव प्रदर्शितः इति कृत्वा वाचनिकी इति उच्यते। वस्तुतः सर्वासु परिभाषासु किंचित् ज्ञापकमस्ति, कश्चन न्यायः अस्ति। अतः तौ न अस्त इति न, भाष्यकृता नैव उपन्यस्तौ एतावन्मात्रेण सा परिभाषा वाचनिकी इति उच्यते। परिभाषेन्दुशेखरस्य भूमिकायां सर्वादौ एव तत्र भूतिकारेण इदं वचनं प्रोक्तं, तद् वचनं ततः भवद्भिः द्रष्टव्यम्। अतः इयं जिज्ञासा भवति, द्वन्द्वादौ द्वन्द्वमध्ये द्वन्द्वान्ते च सूर्यमाणं पदं प्रत्येकम् अभिसंबध्यते अस्मिन् न्याये किं ज्ञापकं का युक्तिः। यतो हि निर्मूलम् इदं वचनं चेत् इदं वचनं कथम् आश्रयितुं शक्यते अस्माभिः। तदा कौमुदी कल्पलतिकायां तत्र लक्ष्मी टीका कृता दीनबंधु झा महोदयेन कौमुदी मूलार्थ विद्योतिन्याम् अयं विषयः प्रतिपादितः। द्वन्द्वान्ते सूर्यमाणं पदं प्रत्येकम् अभिसंबध्यते अयं न्यायः सह विवक्षा मूलकः। यतो हि द्वन्द्वः तत्रैव प्रवर्तते यत्र सह विवक्षा भवति। सह विवक्षानां मिलितानां पदार्थानां एकत्र अन्वयः। यदि एकत्र अन्वयः नास्ति तदा द्वन्द्वः नैव प्रवर्तते, सह विवक्षा न भवति। सह विवक्षा भावे द्वन्द्वस्य प्रवृत्तिर्न भवति। अतः प्रातिपदिकार्थ लिंग परिमाण वचनानि इत्यत्र द्वन्द्वः क्रियते, तदर्थम् आवश्यकमस्ति सह विवक्षा। सह विवक्षा तदा एव जायते यदा द्वन्द्व घटकी भूत पदार्थानां एकत्र अन्वयः। अतएव तन्मूलकोऽयं न्यायः द्वन्द्वान्ते सूर्यमाणं पदं प्रत्येकम् अभिसंबध्यते। अतः अयं न्यायः निर्मूलः नास्ति, अयं न्यायः सविवक्षा मूलकः इति सर्वत्र टीकायां प्रतिपादितं वर्तते। एवं च इदानीं किं जातं, प्रातिपदिकार्थ मात्रे, लिंग मात्रे, परिमाण मात्रे, वचन मात्रे च प्रथमा चत्वारः अंशाः अत्र जाताः वर्तन्ते। तदेव सिद्धांत कौमुद्यां लिखितं मात्र शब्दस्य प्रत्येकं योगः। अत्र प्रौढ़ मनोरमायामपि प्रतीकं दत्तं मात्र शब्दस्य इति। अत्र भैरव मिश्रेण एकः विषयः उपस्थापितः। स विषयः भवद्भिः सर्वैर्विद्वद्भिरपि पर्यालोचनीयः। मात्र शब्दस्य इति उक्तं। मात्र शब्दस्य इति कथने शब्द शब्दस्य उपादानं कृतं। मात्र इत्यस्य प्रत्येकं योगः इति नोक्तं, मात्र शब्दस्य इति उक्तम्। अत्र शब्द शब्दस्य उपादानं किमर्थं तदा वक्ति भैरव मिश्रः। अत्र शब्द शब्दस्य उपादानेन अत्र मात्रच प्रत्ययस्य ग्रहणं नास्ति, मात्र इति शब्दस्य ग्रहणम् इति बोधनाय शब्द शब्दस्य उपादानम्। अतः शब्द शब्दोपादानेन अत्र सूत्रे मात्रचिति प्रत्ययः न गृह्यते, अपितु मात्रचिति शब्दः। अतः तस्य शब्दस्य प्रत्येकं योगः इति अर्थः जायते। किन्तु अयं विषयः भवद्भिः विचार्य अत्र प्रश्नः कर्तव्यः। शब्द शब्दोपादानेनापि प्रत्ययस्य कथं व्यावृत्तिः? शब्दत्वं तावत् सामान्य धर्मः। शब्दत्वं यथा प्रातिपदिके तिष्ठति तथा प्रत्ययेपि तिष्ठति। अतः शब्द शब्दोपादानेन
प्रत्ययस्य व्यावृत्तिः प्रातिपदिकस्य ग्रहणम् इति टीकाकारः प्रतिपादयति। कः आशयः इति भवान् अपि पश्यतु, अहमपि वदामि। इदानीं सर्वविवरणं क्रियते चेत् तदा तत्रैव वयं तिष्ठामः। अतः भवतां कृते अयं प्रश्नः दीयते, एतस्य प्रश्नस्य स्वसमाधानं सर्वे वदन्तु, अहमपि वदामि। अतः अत्र मात्र शब्दस्य प्रत्येकं योगः एवं विवरणं यातम्। अत्र प्रातिपदिकार्थ मात्रे, लिंग मात्रे, परिमाण मात्रे, वचन मात्रे च प्रथमा एवं चत्वारः अंशाः अपि निर्मिताः। किन्तु यस्य मात्र शब्दस्य प्रत्येकं योगः, प्रत्येकम् इति पुनः पुनः उच्यते, न तु प्रत्येकैः। प्रत्येकैः इति क्लिष्ट कल्पनया भवति, तत्र प्रत्येकम् इति अव्ययीभावः, अतएव प्रत्येकं पदैः उच्यते। प्रायेण विद्वद्भिः अस्माभिरपि यदा कदा प्रत्येकस्य भवितुमर्हति, किन्तु तत्र क्लिष्ट कल्पना। अतः प्रत्येकं पदैः यस्य मात्र पदस्य अस्माभिः अन्वयः कृतः तस्य अत्र कः अर्थः। यद्यपि परिष्कार कृता, तस्य सम्यग् अर्थस्य विवरणं कृतमस्ति, किन्तु सामान्य छात्राणां कृते अत्र अर्थवर्णनं क्रियते। मात्र शब्दस्य अत्र अवधारणम् अर्थः। कोशवचनमपि प्रमाणत्वेन अत्र भट्टोजिदीक्षितः स्थापयति। तस्य च अवधारणम् अर्थः। तस्य नाम प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे इति समास घटकीभूतस्य मात्र पदस्य अवधारणम् अर्थः। यतो हि एव पदस्य स्थाने अयम मात्र शब्दः आगतः। एव शब्दस्य अवधारणम् अर्थः मंजूषादौ प्रतिपादितम्। अवधारणस्य त्रैविध्यमपि प्रतिपादितम्। अवधारणं त्रिविधम्: अन्योग व्यवच्छेदः, अयोग व्यवच्छेदः, अत्यन्तायोग व्यवच्छेदः। त्रिषु अवधारणेषु अत्र अवधारणम् अन्योग व्यवच्छेदः इति अग्रे अस्माभिः प्रतिपादनं क्रियते। अतः अत्र मात्र शब्दस्य अवधारणम् अर्थः। अवधारणं नाम निश्चयः, अर्थात प्रातिपदिकार्थ मात्रे प्रथमा। प्रातिपदिकार्थ मात्रं यद् भवति, प्रातिपदिकार्थ मात्रस्य यदा बोध विवक्षा तदा प्रथमा। प्रातिपदिकार्थातिरिक्तः कश्चनपि अर्थः यदि बोधे प्रविशति तत्र प्रथमा विभक्तिर्न भवति। अतः अवधारणम् अत्र निश्चय विशेषः। अवधारणं निश्चयः। कुतः मात्र शब्दस्य अवधारणम् अर्थः कथं क्रियते? तदा कोशः अत्र प्रदीयते। कोशवचनमस्ति मात्रं कार्सन्ने अवधारणे इत्यमरः। अर्थात मात्र शब्दः कार्सन्ने अर्थे अवधारणे च अर्थे वर्तते इति कोशः वक्ति। द्वयस्यापि उदाहरणम् अत्र दत्तमस्ति। मात्रं नाम अवधारणं, यथा प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे, अत्र मात्र शब्दस्य अवधारणम् अर्थः। क्वचित् मात्र पदस्य कार्त्सन्यं साकल्यम् अर्थः भवति। सकलं सर्वम् इत्यर्थः। यथा घट मात्रं रूपवत्, घट मात्रं रूपवद् इति प्रयोगः। अस्य विवरणं यदा वृद्धा कुर्वन्ति घट मात्रं रूपवत्, घट मात्रम् इत्यत्र मात्र पदम् आगतम्। अत्र मात्र पदस्य अवधारणम् अर्थः नास्ति। अत्र मात्र पदस्य सर्वम् इत्यर्थः, कार्त्सन्यम् इत्यर्थः, साकल्यम् इत्यर्थः। यतो हि अस्य विवरणं सर्वे घटाः रूपवन्तः। अत्र कार्त्सन्ये अर्थे मात्र शब्दः वर्तते, किन्तु प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे इति सूत्रे यत् मात्र पदमस्ति तस्य मात्र पदस्य अवधारणम् अर्थः। अवधारणस्य विवरणम् अन्ययोग व्यवच्छेदः इति टीका कृतं वर्तते।
तत्तु तत्रैव पाठ्यते, इदानीं पाठ्यते चेत् बहूनां कृते कष्टं भवति। अतः सामान्य भाषया मात्र शब्दस्य अवधारणानां निश्चयः, अर्थात् तस्य अयम् अभिप्रायः प्रातिपदिकार्थ मात्रस्य यत्र बोधः तत्रैव प्रथमा, प्रातिपदिकार्थातिरिक्तः कश्चन अर्थः यदि बोधे विषयः भवति तदा प्रथमा न भवति। अतः एवञ्च मात्र शब्दस्य प्रत्येकं योगः, प्रकृते मात्र शब्दस्य अवधारणम् अर्थः, क्वचित् मात्र शब्दस्य कार्षण्यम् अर्थः, यथा घट मात्रं रूपवत्, कुतः तस्य विवरणं वृद्धा कुर्वन्ति सर्वे घटाः रूपवन्तः इति। अतः इदानीं सूत्रे चत्वारः अंशाः संवृत्ताः। के अंशाः? प्रातिपदिकार्थ मात्रे प्रथमा, लिंग मात्रे प्रथमा, परिमाण मात्रे प्रथमा, वचन मात्रे च प्रथमा। चतुर्णाम अंशानां सम्यग् अर्थ विवरणं पूर्वं क्रियते, एकैकम् अंशम् आदाय पुनश्च एकैकस्य अंशस्य कानि कानि उदाहरणानि दीक्षित मते भवन्ति, एतत् सर्वं प्रतिपाद्य हरि दीक्षित दिशा एतेषाम् अंशानाम् अनन्तरम् अर्थ विवरणम् अस्माभिः क्रियते। अतः सर्वादौ इदानीं वयं कौमुदीं ग्रन्थं पश्यामः। ये छात्रा अत्र कौमुदीं ग्रन्थं पठितुम् उपविष्टाः तेषां कृते इदानीम् अवसरः। तत्र प्रातिपदिकार्थ मात्रे प्रथमा इति प्रथमः अंशः। अस्य अंशस्य तात्पर्यम् उक्त्वा उदाहरणानि उच्यन्ते। सर्वादौ इयं जिज्ञासा भवति, भवता उच्यते प्रातिपदिकार्थ मात्रे प्रथमा, अर्थात राम इति प्रातिपदिकम्, घट इति प्रातिपदिकम्, श्री इति प्रातिपदिकम्, एभ्यः प्रातिपदिकेभ्यः प्रातिपदिकार्थ मात्रे प्रथमा वक्तव्या। किन्तु यावत् पर्यन्तं कस्तावत् प्रातिपदिकार्थः प्रातिपदिकार्थ स्वरूप विज्ञानं नास्ति, प्रातिपदिकार्थस्य स्वरूपं किम् इत्येव ज्ञानं नास्ति, तदा प्रातिपदिकार्थ मात्रे प्रथमा अस्माभिः कर्तुं न शक्यते। अतः अत्र सूत्रे प्रातिपदिकार्थ शब्देन कः अर्थः ग्राह्यः इति निश्चयः पूर्वम् आवश्यकः। तदर्थं भट्टोजी दीक्षितः वदति, अत्र प्रातिपदिकार्थः नियतोपस्थितिकः, अर्थात एतत् सूत्र घटकीभूतेन प्रातिपदिकार्थ शब्देन नियतोपस्थितिकः अर्थः अस्माभिः गृह्यते। भवद्भिः अत्र ध्यानं दातव्यम्। प्रातिपदिकार्थ शब्देन नियतोपस्थितिकः अर्थः ग्राह्यः इति न वदामि। यत्र गुरुजी अनम्यूट करिए, अनम्यूट। हेलो, म्यूट हो गया जी, म्यूट हो गया जी। गुरुजी म्यूट हो गया, अनम्यूट करिए मुझे। गुरुजी म्यूट है जी। गुरुजी म्यूट, गुरुजी म्यूट हो। गुरुजी म्यूट हो गया, म्यूट हो गया आपका, अनम्यूट करिए गुरुजी। गुरुजी अनम्यूट फोन लगा के कहिए ना। एक मिनट। गुरुजी आवाज नहीं आ रही आपकी, फोन लगाइए। 1 मिनट, आवाज नहीं आ रही है। 1 मिनट लगाना है। गुरुजी अनम्यूट करिए उसको। गुरुजी समय व्यर्थ हो जाएगा आपका। गुरुजी आवाज नहीं आ रही किसी को। गुरुजी आवाज खोलिए। नहीं, कोई गुरुजी को फोन करेगा। गुरुजी अनम्यूट होइए। गुरुजी आपकी आवाज नहीं आ रही है। हेलो, गुरुजी आ गई। कोई आवाज नहीं आ रही। अब आ रही है जी। अनम्यूट करिए गुरुजी। हाँ चलिए। हाँ, सुनाई दे रहा है इस समय। गुरुजी शुरू से शुरू होना है जी। दूसरे ना बोले, सब लोग म्यूट कर,
म्यूट करके रखे हैं, नहीं तो दिक्कत होता है बीच बीच में। चलिए गुरुजी कोई नहीं, 2 मिनट पहले हुआ। अब सुनाई देगा, इसको यहाँ रखते हैं। हाँ हाँ चलिए भाई। श्रूयते इदानीं श्रूयते? हेलो श्रूयते सर्वे? श्रूयते। हाँ तर्हि अत्र प्रातिपदिकार्थ शब्देन नियतोपस्थितिकः अर्थः गृह्यते इति दीक्षितेन प्रोक्तम्। तत्र जिज्ञासा भवति भो प्रातिपदिकार्थ शब्देन कथम अत्र सूत्रे नियतोपस्थितिकः अर्थः गृह्यते, ताम जिज्ञासां समयितुम् इदानीम् अहम् इदानीं प्रयत्नं करोमि। किमस्ति प्रातिपदिकार्थ शब्दस्य व्युत्पत्तिः गतदिने अस्माभिः प्रतिपादिता। प्रातिपदिकस्य अर्थः प्रातिपदिकार्थः। तत्र प्रातिपदिकस्य अर्थः अत्र न्यायदृष्ट्या त्रीणि पदानि सन्ति। प्रातिपदिकार्थः, प्रातिपदिकार्थ इति एकं पदं, ङस् इति द्वितीयं पदं, अर्थ इति तृतीयं पदं। तत्र अर्थ शब्दः अभिधेयपरः। अभिधेयः नाम तत्र अभिधा विषयः, शक्ति विषयः, षष्ठ्यर्थः वृत्तित्वम्। प्रातिपदिकार्थ पदार्थस्य अत्र प्रातिपदिक पदस्य प्रातिपदिकस्य अर्थः इत्यत्र त्रीणि पदानि, प्रातिपदिकमिति, ङस् इति, अर्थ इति। तत्र अर्थ शब्दस्य अभिधेयः अर्थः। अभिधेयः नाम अभिधा विषयः, शक्ति विषयः, ङस् प्रत्ययस्य वृत्तित्वम् अर्थः। प्रातिपदिक शब्दस्य रामादि शब्द स्वरूपम् इति भवता ज्ञायतेव। इदानीं प्रातिपदिकस्य निरूपितत्व संबंधेन षष्ठ्यर्थ वृत्तितायाम् अन्वयः। षष्ठ्यर्थ वृत्तितायाः स्वरूप संबंधेन अर्थ पदार्थैक देशे अभिधायां शक्तौ अन्वयः। एवंच प्रातिपदिकार्थ शब्द व्युत्पत्त्या अयम् अर्थः लभ्यते। प्रातिपदिक निष्ठ शक्ति विषयः अर्थः प्रातिपदिकार्थः। अर्थात प्रातिपदिक निरूपित वृत्तिता विशिष्टा या अभिधा, तस्या अभिधायाः यः यः विषयः अर्थः सर्वोऽपि अर्थः प्रातिपदिकार्थः। सामान्य भाषया इदं वक्तुं शक्यते प्रातिपदिके काचित् शक्तिः तिष्ठति। यथा घट इति प्रातिपदिकम्। अस्मिन् घट प्रातिपदिके एका शक्तिः वर्तते। तस्याः शक्तेः विषयः ये अर्थाः सन्ति ते सर्वेऽपि अर्थाः प्रातिपदिकार्थ पदेन ग्राह्याः। व्युत्पत्त्या इदं लभ्यते। तत्र जिज्ञासा भवति प्रातिपदिक निष्ठ शक्ति विषयी भूताः अर्थाः के इति जिज्ञासायाम् उच्यते। एका कारिकापि व्याकरण संप्रदाये अत्यन्तं प्रसिद्धा अस्माभिः श्रूयते। स्वार्थो द्रव्यञ्च लिङ्गञ्च संख्याकारकमेव च अमी पंचैव नामार्थाः त्रयः केषाञ्चिदग्रिमाः। इयं कारिका कुत्र ग्रन्थे वर्तते संदर्भः क्वापि नैव प्राप्यते, किन्तु प्रायेण सर्वासु प्रसिद्धासु टीकासु प्रातिपदिकार्थ निरूपणावसरे इयं कारिका सर्वैः टीकाकृतभिः समुपस्थाप्यते। अस्तु, यत्र कुत्रापि इयं कारिका भवेत्, इयं कारिका अत्र उपयोगाय भवति। अनया कारिकया पंच अर्थाः प्रातिपदिकस्य प्रतिपादिताः सन्ति। ते च अर्थाः स्वार्थः। स्वार्थः नाम क्वचित् जातिः इति उक्तम्। वस्तुतः स्वार्थ पदेन न केवलं जातिः, अथवा जत्र जाति इति उच्यते तत्र न केवलं जातिः ग्राह्या, अपितु शब्दस्य प्रवृत्ति निमित्तम्। प्रवृत्ति निमित्तम् अत्र स्वार्थ पदेन उच्यते। यथा घट शब्दस्य प्रवृत्ति निमित्तं घटत्वम्, पट शब्दस्य प्रवृत्ति निमित्तं पटत्वम्, पाचक शब्दस्य प्रवृत्ति निमित्तं पाकक्रिया पाचकत्वम्,
अतः स्वार्थ पदेन न केवलं जाति विवक्षिता अपितु स्वार्थ पदेन प्रवृत्ति निमित्तं ग्राह्यम। तच्च प्रवृत्ति निमित्तं क्वचित् जाति, क्वचित् अखंडोपाधि, क्वचित् क्रिया, क्वचित् गुणः, क्वचित् संबंधः, क्वचित् इच्छा एव। अयं विषयः महाभाष्यस्य द्वितीये आहनिके तत्र कैयटे तत्र उद्योते निरूपितः वर्तते। ततः एव अवगन्तव्यम्। प्रकृते स्वार्थ पदेन शब्दस्य प्रवृत्ति निमित्तं पुनः द्रव्यम, द्रव्यम नाम व्यक्तिः, लिंगम स्त्रीत्वं, पुंस्त्वं, नपुंसकत्वं, संख्या एकत्वं, द्वित्वं, बहुत्वं, त्रित्वं, कारकम तत्र कर्ता, कर्म, करणं, संप्रदानम इत्यादीनि कारकाणि। अतः इमे पंच अर्थाः प्रातिपदिकार्थ शब्द व्युत्पत्त्या लभ्यन्ते। अन्वय व्यतिरेकाभ्यामपि प्रातिपदिकानां पंचसु शक्तिः अस्माभिः ज्ञायते। यथा दधि इत्युच्यमाने दधि आने, दधि अस्ति, अत्र विभक्तिर्नास्ति, तथापि दधि द्रव्यम, दधित्वं जातिः, नपुंसकत्वं, एकत्वं, कर्तृत्वं, इमे पंच अर्थाः दधि शब्दोच्चारणानन्तरं प्रतीयन्ते। अतः प्रातिपदिकस्य पंच अर्थाः अन्वय व्यतिरेकाभ्यामपि ज्ञायन्ते। तर्हि प्रातिपदिकार्थ शब्देन अत्र पंचकम प्रातिपदिकार्थ इति पक्षः अंगीक्रियते। तदा सूत्रे लिंगग्रहणं वचनग्रहणं च व्यर्थं भवति। कुतः? प्रातिपदिकार्थ मात्रे प्रथमा इत्युच्यमाने प्रातिपदिकार्थे जातेरपि ग्रहणं, व्यक्तेरपि ग्रहणं, तथैव लिंगस्यापि ग्रहणं, तथैव संख्यायाः अपि ग्रहणं भवति। यथा ब्राह्मणान् भोजय इति कथनानन्तरं मिश्रान् भोजय इति कथनस्य आवश्यकता नास्ति। ब्राह्मणे एव सर्वे मिश्रादयः विशेषाः अंतर्भूताः भवन्ति। अतः पृथक् कथनस्य आवश्यकता न भवति। तथैव प्रातिपदिकार्थे यदि लिंगस्यापि ग्रहणं, संख्यायापि ग्रहणं, तर्हि पृथक् लिंगग्रहणं, वचनग्रहणं व्यर्थं भवति। पश्यत्वपि प्रकृतसूत्रे प्रातिपदिकार्थ जाति व्यक्ति लिंग एवं पाणिनिना नोक्तम्। पृथक्तया जाते ग्रहणं नास्ति, व्यक्तेः ग्रहणं नास्ति। कुतः? प्रातिपदिकार्थ मात्रे प्रथमा इत्युच्यमाने प्रातिपदिकार्थेव जातेः व्यक्तेश्च ग्रहणमस्ति। अतएव अत्र सूत्रे प्रातिपदिकार्थम् इत्युक्त्वा पुनः जाति व्यक्ति इति पदं नैव निक्षिपति सूत्रे भगवान् पाणिनि। यतो हि प्रातिपदिकार्थेव जाति व्यक्त्योर अंतर्भावः। तर्हि प्रातिपदिकार्थ शब्देन पंचानाम अर्थानां ग्रहणं यदा भवति तदा लिंगस्यापि प्रातिपदिकार्थेनैव ग्रहणं, संख्यायाः अपि प्रातिपदिकार्थेनैव ग्रहणम्। अतः पार्थक्येन लिंगग्रहणं वचनग्रहणम् इदानीं व्यर्थं भवति। अत्र एकं विषयं वदामि। सर्वत्र टीकासु इदमेव प्रायेण लिख्यते, लिंगग्रहणं व्यर्थम्। यदि पंचकं प्रातिपदिकार्थः आश्रियते, अत्र त्रिकं प्रातिपदिकार्थः, चतुष्कं प्रातिपदिकार्थः, पंचकं वा प्रातिपदिकार्थः, त्रिषु पक्षेषु लिंगग्रहणस्य वैयर्थ्यमस्ति। किन्तु चतुष्कं प्रातिपदिकार्थः पंचकं वा प्रातिपदिकार्थः इति गृह्यते, तदा लिंगग्रहणस्य यथा वैयर्थ्यं तथैव वचनग्रहणस्यापि वैयर्थ्यं। किन्तु वचनग्रहणस्य वैयर्थ्यं प्रायेण टीकायां न प्रतिपाद्यते। किं कारणं? वस्तुतः वचनग्रहणं तु व्यर्थं, किन्तु वचनग्रहणं व्यर्थं सत् अन्यत् किञ्चित् बोधयति। इह उक्तार्थानाम् अप्रयोगः इति न्यायस्य अनित्यत्वम्। अतएव एतस्मिन् सन्दर्भे प्रायेण वचनग्रहणस्य चर्चा न क्रियते। अतः इदं तु सत्यं, प्रातिपदिकार्थ शब्देन त्रिकं, चतुष्कं,
पंचकम व प्रातिपदिकार्थ यदा गृह्यते तदा सूत्रे लिंग ग्रहणम व्यर्थम भवति। अतः लिंग ग्रहण सामर्थ्यात् लिंग ग्रहण सार्थक्याय काचित् कल्पना कर्तव्या। कासा कल्पना? तदा उच्यते भट्टोजी दीक्षितेन प्रातिपदिकार्थ शब्देन नियतो उपस्थितिकः प्रातिपदिकार्थः ग्राह्य। अर्थात सूत्रे लिंग ग्रहण सामर्थ्यात् योग बलेन यस्तावत् अर्थः लभ्यते तादृशः प्रातिपदिकार्थः नैव गृह्यते, अपितु कश्चन पारिभाषिकः प्रातिपदिकार्थः ग्राह्य, विशेषः प्रातिपदिकार्थः ग्राह्य। सच प्रातिपदिकार्थः कः इति जिज्ञासायाम् आह भट्टोजी दीक्षितः नियतोपस्थितिकः प्रातिपदिकार्थः। अर्थात प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा इति सूत्र घटकेन प्रातिपदिकार्थ शब्देन प्रातिपदिकस्य अर्थः प्रातिपदिकार्थः इति व्युत्पत्त्या यस्तावत् सामान्यार्थः पंचकम प्रातिपदिकार्थ इति लब्धः तस्य अत्र ग्रहणं नास्ति, अपितु अत्र विशेषः प्रातिपदिकार्थः। सच विशेषः प्रातिपदिकार्थः कः? तस्य किं स्वरूपं? तदा उच्यते नियतोपस्थितिकः प्रातिपदिकार्थः। अत्र एका भ्रान्तिः छात्रेषु जायते। अहं भ्रान्तिमेव मन्ये। काश्यां यदा अहं छात्रम् आसम् तस्मिन् काले वयं सर्वत्र पृच्छामः, भो ज्ञापकं तदेव वरं यस्य स्वांसे चारितार्थ्यं वचन सिद्धिः फलम् अन्यत्र। तत्र तृतीयम् अपेक्षितं भवति ज्ञापके। यथा बाह उठ इति सूत्रे उठ ग्रहणं ज्ञापकम् अस्ति। असिद्धं बहिरंगे असिद्धम अंतरंगे बहिरंगम इति परिभाषायाः। एवमेव बहुत्र ज्ञापकानि सन्ति। यैस्तावत् ज्ञापकैः तानि तानि वचनानि ज्ञाप्यन्ते। यथा साधक तमम करणम्, अत्र तमप ग्रहणं व्यर्थं सद ज्ञापकम्। अस्मिन् कारकाधिकारे शब्द सामर्थ्य गम्यः प्रकर्षो नाश्रियते इदं वचनं तस्य स्वांसे चारितार्थ्यं फलं गंगायां घोषः। अतः प्रकृते छात्राः किं वदन्ति? प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा इति सूत्रे लिंग ग्रहणं व्यर्थं सद ज्ञापयति। किं ज्ञापयति? अत्र सूत्रे नियतोपस्थितिकः अर्थः प्रातिपदिकार्थ इति गृह्यते। इदं वचनम्, अतः तस्य फलं किम्? एतत् सर्वं वक्तव्यम्। वस्तुतः अहं तथा न पश्यामि। अत्र किमस्ति? प्रातिपदिकार्थ शब्दस्य लक्षणा अस्ति। सामान्यार्थ बोधकं यत् प्रातिपदिकार्थ पदं तत् प्रातिपदिकार्थ पदं स्वीयं सामान्यम अर्थं विहाय नियतोपस्थितिकार्थे इदानीं लाक्षणिकम्। अर्थात प्रातिपदिकार्थ शब्दः विशेषम अर्थं बोधयितुं यदा प्रवृत्तं तदा लक्षणया एव प्रवर्तते। तत्र लक्षणायां तात्पर्य ग्राहकं किंचिद अपेक्षते। तत् तात्पर्य ग्राहकं लिंग ग्रहणम्। अर्थात भगवान पाणिनिः अत्र सूत्रे प्रातिपदिकार्थ शब्देन सामान्यं प्रातिपदिकार्थं नैव इच्छति, अपितु प्रातिपदिकार्थ शब्दस्य कुत्र तात्पर्यं? नियतोपस्थितिकार्थे। तत्र तात्पर्य ग्राहकं किं? सूत्रस्थं लिंग ग्रहणम् इति अहं विभावयामि। अतः तादृशमत्र वचनम् अन्यत्र फलम् इत्यादिकं नैव अन्वेष्टव्यम्। अत्र प्रातिपदिकार्थ शब्देन नियतोपस्थितिकः अर्थः गृह्यते। तत्र तात्पर्ये प्रमाणं लिंग ग्रहणम्। अस्तु, भवतापि इदं व्याख्यानं श्रोतव्यं, तत्र मन्तव्यं। यदि कश्चन विशेषः अस्ति सविशेषः अत्र अवश्यं भवतापि सविशेषः उपस्थापनीयः। भवतां समेषां कृते प्रायेण कश्चन अवसरः अस्माभिः दीयते। एवञ्च किं जातं? सूत्रे लिंगग्रहण सामर्थ्यात् अत्र प्रातिपदिकार्थ शब्देन नियतोपस्थितिकः अर्थः गृहीतः। तर्हि किं जातम् इदानीं? लिंगग्रहणस्य सार्थक्यं। पूर्वम् अत्र पुनः पुनः अहं वदामि,
अस्य सूत्रस्य व्युत्पत्ति दृष्ट्या महान् लाभः। छात्राणां कृते कश्चन क्लेशोऽपि जायते, किन्तु अहम् अत्र प्रयते भवतां कृते तथा क्लेशो न भवेत्। इदानीं प्रातिपदिकार्थमात्रे प्रथमा इत्यत्र प्रातिपदिकार्थ शब्देन नियतोपस्थितिकः अर्थः गृहीतः। तदा एतस्य कानि कानि उदाहरणानि तदा भट्टो दीक्षितः वदति, भाषायां जे अलिंगाः शब्दाः सन्ति अथवा जे नियतलिंगकाः शब्दाः सन्ति ते सर्वेपि शब्दाः प्रातिपदिकार्थ मात्रे प्रथमा इत्यस्य उदाहरणानि भवितुम् अर्हन्ति। ये च शब्दाः अनियतलिंगकाः ते शब्दाः प्रातिपदिकार्थ मात्रे प्रथमा इत्यस्य उदाहरणानि न भवन्ति, अपितु लिंग मात्रे प्रथमा इत्यस्य उदाहरणानि भवन्ति। यथा उदाहरणानि अपि तत्र दत्तानि। अलिंगाः शब्दाः अव्यय शब्दाः, यथा उच्चैः निच्चैः, अर्थात उच्चैः निच्चैः इति अलिंग शब्दाः भवन्ति। मूल शब्दः उच्चैः निच्चैः इति। एवमेव कृष्ण, श्री, ज्ञान इत्यादयः नियतलिंगकाः शब्दाः प्रातिपदिकार्थ मात्रे प्रथमा इत्यस्य उदाहरणानि। ये तावत् अनियतलिंगकाः तटः, तटी, तटं ते सर्वेपि शब्दाः इदानीं लिंग मात्रे प्रथमा इत्यस्य उदाहरणानि भवन्ति दीक्षित मते। कथं भवन्ति? एतन् निर्णयाय अस्माभिः नियतोपस्थितिकार्थः अवगन्तव्यः। इदानीं यथा मघवा इत्यस्य टीका विडौजा तद्वत् जातम्। प्रातिपदिकार्थ शब्द श्रवणेन कश्चन झटिति अर्थः उपुध्यते, किन्तु नियतोपस्थितिकार्थः कः इदानीम् अस्माभिः निरूपणीयः। तदा अत्र समासः अस्ति नियता उपस्थितिः यस्य अर्थस्य सः अर्थः नियतोपस्थितिकः। नियत श्रूयते? श्रूयते गुरुदेव। हाँ, नियता उपस्थितिः यस्य सः नियतोपस्थितिकः। अत्र पदद्वयं वर्तते। नियता इति पदम्, उपस्थिति इति पदम्, उभयोः पदयोः अत्र बहुव्रीहि समासः। तत्र नियत शब्दः, नियता इति शब्दः यतो यत्र विशेष्य भूता उपस्थितिः वर्तते, अतएव नियता इति स्त्रीलिंगे प्रयोगः। नियता इत्यस्य व्यापिका निश्चिता इत्यर्थः, व्यापिका इत्यर्थः। उपस्थिति ज्ञानम् कीदृशं ज्ञानम् इति अग्रे वर्ण्यते। अत्र उपस्थिति शब्देन शाब्दबोध रूपः अर्थः विवक्षितः इति परिष्कारे विवेचनं भवति। इदानीं तु उपस्थितिर्नाम ज्ञानम्। यद्यपि न्यायशास्त्रे उपस्थिति शब्देन पदार्थ स्मरणं गृहीतम्, किन्तु अत्र पंक्तौ उपस्थिति शब्दस्य पदार्थ स्मरणं नास्ति अर्थः, अपितु पदार्थोपस्थितेः अनन्तरं यस्तावत् बोधः उत्पद्यते सैव बोधः अत्र उपस्थिति पदेन गृह्यते, किन्तु स विषयः इदानीं न निरूप्यते। छात्राणां कृते क्लेशः भवति। यदा परिष्कारः वर्ण्यते तस्मिन् काले वयं वर्णयामः। इदानीम् उपस्थिति शब्दस्य ज्ञानम् अर्थः इति उच्यते। उपस्थितिस्तावत् ज्ञानम्। नियता इति शब्दस्य व्यापिका। यस्य इत्यत्र पदद्वयम्, ङस् इति षष्ठी, अयत् इति सर्वनाम पदम्। यत् पदेन अर्थः विवक्षितः, षष्ठ्यर्थः संबंधः। एवंच नियता उपस्थितिर्यस्य इति विग्रह वाक्यम्, अनियतो उपस्थितिकः इति समास स्वरूपम्। विग्रह वाक्यात् कः अर्थः, समासेन च कः अर्थः उपुज्यते इति इदानीम् अवगन्तव्यम्। विग्रहेण एवं प्रतीयते यदर्थ संबंधी उपस्थितिः व्यापिका सह नियतोपस्थितिकः। अवगतम्? यस्य अर्थस्य उपस्थितिः
व्यापिका भवति, यस्य अर्थस्य उपस्थिति ज्ञानं व्यापकं भवति, स अर्थः नियतोपस्थितिकः। यथा राम इति पदमस्ति, राम पद श्रवणानन्तरं श्रोतुः आत्मनि तत्र रामस्य, रामत्वस्य, पुंस्त्वस्य एतेषां त्रयाणाम् उपस्थितिः ज्ञानं नियमेन जायते। यत्र यत्र राम इति प्रातिपदिकम् अस्माभिः श्रूयते तत्र तत्र नियमेन रामस्य, रामत्वस्य, पुंस्त्वस्य एतत् तृतीयस्य उपस्थितिः ज्ञानं नियमेन भवति। अतः राम प्रातिपदिकापेक्षया राम रामत्व पुंस्त्वानां या उपस्थितिः यज् ज्ञानं तज् ज्ञानं व्यापकम्। अतः इमे त्रयः अर्थाः राम प्रातिपदिकस्य नियतोपस्थितिकार्थाः। अतः इदानीं किम् आयातं? राम प्रातिपदिकस्य द्वेधा अर्थाः सन्ति। केचन अर्थाः नियतोपस्थितिकाः, केचन च अर्थाः अनियतोपस्थितिकाः। यथा राम प्रातिपदिकस्यैव कारकमपि अर्थः, कर्ता कर्म करणं संप्रदान अपादानम् इमानि कारकाणि अपि राम प्रातिपदिकस्यैव अर्थाः सन्ति। किन्तु रामः अस्ति यदा उच्यते तदा रामः, रामत्वं, पुंस्त्वम् एतत्त्रयं प्रतीयते। किन्तु रामम् आनय इति उच्यमाने रामः प्रतीयते, रामत्वं प्रतीयते, पुंस्त्वं प्रतीयते, किन्तु कर्मापि अर्थः प्रतीयते। तथैव रामेण इति उच्यमाने रामः प्रतीयते, रामत्वं प्रतीयते, पुंस्त्वं प्रतीयते, किन्तु इदानीं कर्म रूपः अर्थः नैव प्रतीयते, कर्तृरूपः अर्थः प्रतीयते। अतः कर्मादयः अर्थाः राम प्रातिपदिकस्य सन्ति, किन्तु ते अर्थाः अनियतोपस्थितिकाः। तेषां कर्मादीनां राम प्रातिपदिकेन सर्वत्र ज्ञानं न भवति, क्वचित् ज्ञानं भवति, क्वचित् ज्ञानं न भवति। अतः राम प्रातिपदिकस्य, राम प्रातिपदिकनिष्ठ शक्ति विषयत्वेपि कर्मादयः अर्थाः एतत् सूत्र घटक प्रातिपदिकार्थ शब्देन नैव गृह्यन्ते, अपितु राम प्रातिपदिकेन सर्वत्र प्रतीयमानाः ये अर्थाः, बोध विषयाः ये अर्थाः भवन्ति, रामः, रामत्वं, पुंस्त्वम् एतत् तृतीयं नियतोपस्थितिकम्। इमे त्रयः अर्थाः राम प्रातिपदिकस्य नियतोपस्थितिकार्थाः। अतः तावन् मात्रस्य बोधः अपेक्षते, तावन् मात्रस्य बोधः इष्यते, तदा प्रथमा भवति। रामः इति उच्यमाने, हाँ हेलो बोलिए। हाँ किम श्रूयते? आपकी ही आवाज गूंज रही थी। एवं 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 हाँ इदानीं साधु अस्ति। हाँ तर्हि रामः इति उच्यमाने यदा राम प्रातिपदिकात् प्रथमा विभक्ति भवति, सुविभक्ति भवति, तर्हि रामः इति उच्यमाने कर्तुः प्रतीति, कर्मणः प्रतीति, करणस्य वा प्रतीतिर्नास्ति। रामः इति उच्यमाने केवलं रामः, रामत्वं, पुंस्त्वं प्रतीयते। यदि तत्र कर्तुः प्रतीति कर्तृत्वेन अस्ति तदा तु तृतीया विभक्तिर्जायते, तत्र प्रथमा विभक्तिर्न भवति। तत्र रामः कर्ता इति प्रतीयते, किन्तु सा प्रतीतिः आर्थिकी। यतोहि रामः गच्छति इत्यत्र तिङर्थः कर्ता, तेन कर्त्रा साकम् अभेदेन राम पदार्थस्य अन्वयः भवति, अतएव तत्र कर्तृत्वं तत्र प्रतीयते। वस्तुतः प्रथमया तत्र कर्तुः
कर्त्रादि अर्थानां विवक्षा नास्ति तत्रैव प्रथमा। यत्र च कर्तुः प्रतीतिः इष्यते कर्तृत्वेन कर्मणः वा प्रतीति तत्र प्रथमा विभक्तिर्न भवति। एवञ्च राम प्रातिपदिकस्य रामः रामत्वं पुंस्त्वम् एतत् तृतीयं नियतो उपस्थितिकम्। एकः अर्थः यद्यपि नियतो उपस्थितिकः नास्ति संख्यारूपः अर्थः। रामः इति उच्यमाने रामस्य प्रतीति रामत्वस्य प्रतीति पुंस्त्वस्य प्रतीति तु व्यापिका, किंतु एकत्वस्य उपस्थितिः ज्ञानं व्यापकं नास्ति। किंतु तथापि प्रथमा जायते। कथं? स्वयमेव अग्रे उच्यते। यतो हि प्रातिपदिकार्थिति सूत्रस्य द्वैक्योर्द्विवचनैक वचने संख्या विधिना साकं एक वाक्यता जायते। अतः संख्यायाः आधिक्येपि प्रथमा प्रवर्तते इति व्याख्याकाराः वदन्ति। किंतु तदवत् कर्मादीनां यत्र आधिक्यं तत्र प्रथमा न भवति। कर्मणः नियतोपस्थितिकत्वाभावात्, कर्तुः नियतोपस्थितिकत्वाभावात्, संप्रदानस्य नियतोपस्थितिकत्वाभावात्। अतः नियतोपस्थितिका इत्यस्य अर्थः भवति यस्य अर्थस्य उपस्थितिः प्रतीतिः बोधः नियता व्यापिका। अत्र अयं विषयः न विस्मर्तव्यः। अत्र व्यापकत्वम् अर्थे न व्यापकत्वम् उपस्थितौ, अर्थात यदर्थ विषयिणी उपस्थिति व्यापकः व्यापिका स अर्थः नियतो उपस्थितिकः। अतः व्यापकत्वम् उपस्थितौ अनियतो उपस्थितिकार्थत्वम् अर्थे, अर्थात यस्य अर्थस्य संबंधिनी उपस्थितिः ज्ञानं व्यापकं भवति स अर्थः नियतोपस्थितिकार्थः इति विग्रहवाक्येन बोधः। नियतोपस्थितिका इति समासेन तु प्राचाम्मते बोधवैलक्षण्यम्। अत्र विशेष विशेषण भावः विपरीतः भवति। समासवाक्याद् बोधस्तु व्यापका भिन्न उपस्थिति विषयः अर्थः नियतोपस्थितिकः। अर्थात व्यापिका या उपस्थितिः तद विषयी भूतः अर्थः नियतोपस्थितिकः। अतः विशेष विशेषण भावस्य वैपरीत्यं प्राचाम्मते भवति बहुव्रीहि स्थले। अयमपि विषयः शेखरे तत्र महता समारंभेण प्रपंचितः। तत्र वृत्ति विग्रहयोः यद्यपि समानार्थकत्वं किन्तु विशेष विशेषण भाव व्यत्यासेनापि वृत्तिर्भवति इति प्राचाम्मतम्। तन्मतानुसारेण इदानीम् अस्माभिः उक्तम्। यतो हि नियता उपस्थिति यस्य इति विग्रहवाक्यात् अयं बोधः भवति यदर्थ संबंधिनी उपस्थिति व्यापिका। नियतोपस्थितिकः इति समासपदेन तु व्यापको उपस्थिति विषयः अर्थः नियतोपस्थितिकार्थ इति बोधः भवति। एवञ्च पश्यतु इदानीं नियतलिङ्गकाः ये शब्दाः सन्ति कृष्णः श्री ज्ञान राम इत्यादीनि यावन्ति अपि नियतलिङ्गकानि प्रातिपदिकानि भवन्ति तेषु सर्वेषु नियतलिङ्गकेषु शब्देषु प्रवृत्तिनिमित्तं तदाश्रयः अथ च लिङ्गम् अर्थात जाति व्यक्ति लिंगम एतेषां त्रयाणाम् अर्थानां नियमेन भानं भवति। अतः लिंगस्यापि नियतोपस्थितिकत्वात् प्रातिपदिकार्थ मात्रे लिंगस्यापि तत्र अंतर्भावः कुत्र नियतलिङ्गकेषु स्थलेषु। अतः तत्र प्रातिपदिकार्थ मात्रे प्रथमा इत्यंशेनैव प्रथमा जायते। यत्र लिंगमेव नास्ति यथा उच्चैः निच्चैः अत्र उच्चैस्थिति यत् प्रातिपदिकं तत् तेन प्रातिपदिकेन उच्चैः पदार्थः उच्चैस्त्वञ्च द्वयं भासते। यद्यपि संबंधोऽपि भासते तत्र उच्चैः उच्चैस्त्वयोः संबंधः प्रतीयते किन्तु संबंधः तु नान्तर्यकः सः आगच्छत्येव। यथा राम इति उच्यमाने रामस्य प्रतीति रामत्वस्य प्रतीति तयोः संबन्धस्यापि प्रतीतिर्भवति। भवतु नाम स तु नान्तर्यकः संबन्धः तु आगच्छत्येव। अतः तद्बोधेऽपि प्रथमा जायते। अतः अत्र उच्चै इति कथ्यमाने उच्चै उच्चैस्त्वं द्वयस्य प्रतीतिः
द्वयमपि नियतो उपस्थितिकम् तत्र अतिरिक्तः कश्चन अर्थः नास्ति सर्वत्र द्वयस्य बोधः अतः तन्मात्र बोधाय प्रातिपदिकार्थ मात्रे प्रथमा इत्यंशेन तत्र प्रथमा विभक्ति जायते एवंच उच्चैः निच्चैः अलिंगाः शब्दाः प्रातिपदिकार्थ मात्रे प्रथमा इत्यस्य उदाहरणानि भवन्ति। नियतलिंगकाः ये शब्दाः सन्ति कृष्णः श्रीः ज्ञानम् अत्र लिंगस्यापि नियतो उपस्थितिकत्वात् तत्र जातिः व्यक्ति लिंगम त्रयः अर्थाः नियतोपस्थितिकाः तावन्मात्रस्य बोधः इष्यते अतः तन्मात्र बोधाय अत्रापि प्रथमा जायते। किंतु अनियतलिंगकाः तटादयः ये शब्दाः सन्ति यथा तटः तटी तटम तत्र तट प्रातिपदिक श्रवणानन्तरं सर्वत्र तटस्य तटत्वस्य च नियमेन प्रतीतिः बोधः भवति किंतु स्त्रीत्वस्य पुंस्त्वस्य नपुंसकत्वस्य वा त्रयाणां सर्वत्र प्रतीतिर्न जायते। यदा विसर्गस्य संविभ्यारः तदा तट प्रातिपदिकेन तट तटत्वं प्रतीयते सहैव पुंस्त्वं प्रतीयते स्त्रीत्वस्य प्रतीतिर्नास्ति नपुंसकत्वस्य वा प्रतीतिर्नास्ति नपुंसकत्वस्य वा प्रतीतिर्नास्ति। एवमेव तटीति यदा उच्यते निस संविभ्यारः तदापि तटस्य तटत्वस्य च प्रतीतिः किंतु अथ च स्त्रीत्वस्य प्रतीतिः किंतु पुंस्त्वस्य नपुंसकत्वस्य प्रतीतिर्नास्ति। तटमिति उच्यमाने यदा अम इत्यस्य संविभ्यारः तदा नपुंसकत्वस्य प्रतीतिः स्त्रीत्व पुंस्त्वयोर प्रतीतिर्नास्ति। अतः अत्र तट प्रातिपदिकेन किमपि लिंगम नियमेन न प्रतीयते अतः लिंगम न नियतो उपस्थितिकम्। अतः लिंगाधिक्ये प्रथमा विधानाय सूत्रे लिंग ग्रहणं सार्थकम्। यतो हि तटः तटत्वम् एतद्द्वयं नियतो उपस्थितिकम्। अतः द्वौ तट प्रातिपदिकस्य प्रातिपदिकार्थौ भवतः किंतु सूत्रे मात्र ग्रहणं कृतं प्रातिपदिकार्थ मात्रेव प्रथमा प्रातिपदिकार्थ मात्रे प्रथमा अत्र प्रातिपदिकार्थापेक्षया लिंगम अधिकम अतः लिंगाधिक्ये प्रथमा विधानाय सूत्रे लिंग ग्रहणं सार्थकम इति दीक्षितः वदति। एवंच आहत्य किं जातम् ये शब्दाः अलिंगाः अव्यय शब्दाः अथवा नियतलिंगकाः ये शब्दाः सन्ति कृष्णः श्री ज्ञान एवं भूताः ये शब्दाः सन्ति तेभ्यः सर्वेभ्यः शब्देभ्यः प्रातिपदिकार्थ मात्रे प्रथमा इत्यंशेन प्रातिपदिकार्थे प्रथमा भवति। ये च शब्दाः तत्र अनियतलिंगकाः सन्ति यथा तटः तटी तटम तत्र लिंगम नियतो उपस्थितिकं नास्ति अतः लिंगाधिक्यं तत्र वर्तते। यतो हि लिंग मात्रे विद्यमानं किंचित प्रातिपदिकं न भवति। लिंग मात्रे वर्तमानं प्रातिपदिकं स्त्री पुं नपुंसक नपुंसक प्रातिपदिकानि तत्र तु प्रातिपदिकार्थ मात्रे इत्यंशेन प्रथमा। अतः लिंग मात्रे अन्यत् किंचित प्रातिपदिकं विद्यमानं नास्ति। प्रातिपदिकार्थः सर्वत्र भवत्येव। अतः लिंग मात्रे इत्यत्र मात्र पदेन प्रातिपदिकार्थेतरस्य व्यावृत्तिः न तु प्रातिपदिकार्थस्य व्यावृत्तिः। अतः लिंग मात्रे इत्यस्य अर्थः भवति प्रातिपदिकार्थापेक्षया यत्र लिंग मात्रम अधिकं भासते ततः अपि प्रथमा। यथा तटः तटी तटम तटः इत्यत्र प्रातिपदिकार्थः अर्थात नियतो उपस्थितिकार्थः तटः तटत्वम् एतद्द्वयम् तदतिरिक्तं वर्तते लिंगम पुंस्त्वम्। अतः लिंग मात्रस्य आधिक्यं वर्तते। लिंग मात्राधिक्येपि तट शब्दात् प्रातिपदिकार्थ मात्रे प्रथमा लिंग मात्रे प्रथमा इत्यंशेन प्रथमा जायते। एवमेव तटम इत्यत्र तट प्रातिपदिकस्य प्रातिपदिकार्थः तटः तटत्वं तदधिकमस्ति किं नपुंसकत्वम्। अतः प्रातिपदिकार्थापेक्षया
प्रातिपदिकार्थापेक्षानां नियतोपस्थितिकार्थौ यौ अर्थौ तट तटत्व रूपौ तदपेक्षया अधिकं वर्तते नपुंसकत्वम्, अतः लिंगाधिक्येपि लिंग मात्रे प्रथमा इत्यंशेन प्रथमा भवति। तथैव तटी इत्यत्रापि तट तटत्वं द्वयं नियतोपस्थितिकं तदधिकम् अस्ति तत्र लिंगम्, अतः लिंगाधिक्येपि प्रथमा भवति। किंतु अयं विषयः भवता अग्रेपि न विस्मर्तव्यः। नियत लिंगकेषु अनियत लिंगकेषु वा तत्र प्रातिपदिकार्थ मात्रे प्रथमा भवतु, लिंग मात्राधिक्ये वा प्रथमा भवतु, सर्वत्र प्रथमा स्वार्थे अर्थात प्रातिपदिकार्थे व दीक्षित मते। परिमाणस्य अन्या कथा सा कथा तत्रैव उच्यते, किंतु प्रातिपदिकार्थ मात्रे यत्र प्रथमा क्रियताम् अथवा यत्र लिंगाधिक्ये प्रथमा क्रियते उभयत्रापि प्रथमा स्वार्थेव भवति। अयं विषयः न विस्मर्तव्यः, यतो हि अमुं विषयम् अधिकृत्य परिमाण मात्रे प्रथमा इत्यत्र महती चर्चा क्रियते। अतः इदानीं सामान्येन कौमुदी ग्रन्थस्य अभिप्रायः वर्णितः। अग्रे टीकायां व्यापकत्वं किं व्याप्यत्वं किं कथं भवति एतत् सर्वं तु परिष्कार ग्रन्थे निरूप्यते। इदानीम् अग्रे किञ्चित् चलामः। अत्र यथा दीक्षितः वदति मनोरमायाम्, इदानीं पंक्तिं पश्यन्तु। प्रातिपदिकार्थादीनि एव तन्मात्रम् इत्यवकारेण अस्वपद विग्रह। यथा मया पूर्वम् उक्तं, प्रातिपदिकार्थस्य लिंगञ्च परिमाणञ्च वचनञ्चेति प्रातिपदिकार्थ लिंग परिमाण वचनानि, प्रातिपदिकार्थ लिंग परिमाण वचनानि एव इति प्रातिपदिकार्थ लिंग परिमाण वचन मात्रम्। अत्र अस्वपद विग्रह नित्य समासस्य अस्वपद विग्रह। समासः कथं केन प्रकारेण गत दिने अस्माभिः सर्वं निरूपणं कृतं, किन्तु अत्र यथा ग्रन्थः अस्ति तथा अवधानं न कर्तव्यम्। वस्तुतः अत्र पश्यतु दीक्षितः किं लिखति, प्रातिपदिकार्थादीनि एव इति तन्मात्रम्। एवं भवति किम्? वस्तुतः तत्र अर्थः अवगन्तव्यः। यथा विवरण स्वरूपमेव नास्ति, विग्रहस्तु प्रातिपदिकार्थ लिंग परिमाण वचनानि एव इति प्रातिपदिकार्थ लिंग परिमाण वचन मात्रम्। अत्र वदति प्रातिपदिकार्थादीनि एव इति तन्मात्रम्। अत्र तन्मात्रम् इति कथं भवति? एवं यदि शब्दतः विग्रहः अंगीक्रियते तदा तु प्रातिपदिकार्थादि मात्रम् इति समासो स्वरूपं स्यात्, किन्तु अत्र अभिप्रायः ग्राह्यः। तत्पदेन यथा तन्मात्रम् इत्यत्र तत्पदमस्ति, तत्पदेन प्रातिपदिकार्थ लिंग परिमाण वचन एतावत् पर्यन्तं ग्राह्यम्। प्रातिपदिकार्थादीनि इत्यत्र आदिपदेन सर्वं योज्यं। किं? प्रातिपदिकार्थ लिंग परिमाण वचनानि एव। तेन वस्तुतः एवं प्रकारेण विग्रह न भवति, किन्तु तावान् विग्रह क्रियते चेत् तत्र कालः गच्छति। अतएव शास्त्रकाराः लघुभूतं पन्थानम् अनुसरन्ति। वस्तुतः प्रातिपदिकार्थादीनि अत्र आदिपदेन अन्यानि पदानि तत्र ग्राह्यानि। एवमेव तन्मात्रम् इत्यत्र तत्पदेन प्रातिपदिकार्थ लिंग परिमाण वचन पर्यन्तं ग्राह्यम्। एवंच वस्तुतः विग्रह वाक्यं भवति प्रातिपदिकार्थ लिंग परिमाण वचनानि एव इति विग्रह वाक्यं। समास स्वरूपं तु सूत्रे अस्त्येव प्रातिपदिकार्थ लिंग परिमाण वचन मात्रम् इति। एवंच अस्वपद विग्रह कथमत्र समासः? गद्दिने मया प्रोक्तं मयूरवंशकादित्वात् समासः। प्रातिपदिकार्थ लिंग परिमाण वचनानि एव अत्र लौकिक विग्रह वाक्यम्। अलौकिक विग्रह वाक्यं तु प्रातिपदिकार्थ लिंग परिमाण वचन जस मात्र सु। अत्र मयूरवंशकादयश्च इत्यनेन अत्र समासः भवति। वस्तुतः अयं समासः तत्पुरुष समासः। तत्रैव सूत्रे एकं वचनमपि कल्प्यते। किं? मात्रान्तरयोः नित्य समासः क्लीबत्वञ्च। अतः अत्र मात्रपदेन नित्य समासः, अथ च नपुंसकता क्लीबता अपि भवति।
अतएव प्रातिपदिकार्थ लिंग परिमाण वचन मात्रम इति प्रयोगः। इदानीं यथा मया पूर्वमुक्तं प्रातिपदिकार्थ मात्रे प्रथमा इत्यंशस्य नियतलिंगकाः शब्दाः उदाहरणानि भवन्ति इति दीक्षितेन प्रतिज्ञां कृत्वा उदाहरणानि दत्तानि। कानि च तानि उदाहरणानि? कृष्णः, श्रीः, ज्ञानम् एतावन्ति उदाहरणानि तत्र दत्तानि सन्ति। उदाहरणे आक्षेपः स्वयमेव शंकां विधाय भट्टोजि दीक्षितः तम ग्रंथं स्वस्पष्टयति यत् श्रोतॄणां शंका न भवेत्। शंकायाः अपाकरणं स्वयमेव दीक्षितेन क्रियते। अत्र मूले उक्तं नियतलिंगकाः शब्दाः प्रातिपदिकार्थ मात्रे प्रथमा इत्यस्य उदाहरणानि। आदौ एव किम् उदाहरणं दत्तं? कृष्णः इति। कृष्ण प्रातिपदिकं तु नियतलिंगकं नास्ति। कृष्ण इति प्रातिपदिकम् अनियतलिंगकं भवति। यतोहि अत्र महान् विचारः अस्ति। भवतां कृते अहम् उपस्थितः, प्रायेण वैयाकरणाः वयं च अत्र पाठयामः, किन्तु कोशग्रन्थं न पश्यामः। कोशस्तावत् अवश्य अत्र द्रष्टव्यः। अत्यन्तं रुचिकरः अत्र कोशग्रन्थः। अत्र कृष्ण शब्दः यथा अत्र मूले लिखितं तत्पूर्वं प्रतिपादयामि। भट्टोजि दीक्षितः वदति कृष्ण शब्दः द्वेधा वर्तते, नियतलिंगकः अनियतलिंगकश्च। यदा कृष्ण शब्दः नील रूपवती अर्थे भवति द्रव्ये तदा अयं कृष्ण शब्दः अनियतलिंगकः। तदा अयं कृष्ण शब्दः प्रातिपदिकार्थ मात्रे प्रथमा इत्यस्य उदाहरणं नास्ति। तदा तु लिंग मात्रे प्रथमा इत्यस्य उदाहरणम्। अतएव कृष्णा शाटिका, कृष्णं फलं, कृष्णः पुरुषः। यदा नील वर्णवती द्रव्ये कृष्ण शब्दस्य वृत्तिः, अर्थात जब रंग को कहता है, रंग वाले को कृष्ण शब्द कहता है। कृष्णः तत्र संस्कृत भाषायाम् उच्यते नीलः। लोक भाषा में नील का अर्थ काला अर्थ नहीं होता है, किंतु संस्कृते यदा नील शब्दः प्रयुज्यते तदा नीलस्य अर्थः भवति कृष्णः काला। यथा आगच्छति नीलो घटः। नीलो घटः इत्यस्य ब्लू इत्यर्थः नास्ति। यदा अपरिपक्वावस्थायां घटः तिष्ठति तदा घटः कृष्णः भवति। पाकानन्तरं घटः रक्तः घटः जायते। अतः कृष्ण शब्दस्य यदा नील रूपवती द्रव्य प्रयोगः तदा कृष्ण शब्दः अनियतलिंगः। अयं कृष्ण शब्दः तदा प्रातिपदिकार्थ मात्रे प्रथमा इत्यस्य उदाहरणं नास्ति। किंतु यदा कृष्ण शब्दः भगवती वासुदेवे श्रीकृष्णे प्रयुज्यते तदा तु तत्र नियमेन पुल्लिंगः भवति। तत्र पुंस्त्वमेव प्रतीयते तेन शब्देन, अन्यत् किंचित् लिंगं नैव प्रतीयते। अतः भगवती वासुदेवे कृष्ण शब्दस्य नियतलिंगकत्वात् अयं कृष्ण शब्दः भवति प्रातिपदिकार्थ मात्रे प्रथमा इत्यस्य उदाहरणम्। अर्थात किमायातम्? यदा कृष्ण शब्दः कृष्ण वर्ण विशिष्टं द्रव्यं ब्रूते तदा अनियत लिंगम कृष्ण प्रातिपदिकम् अस्ति। तदा लिंग मात्रे प्रथमा इत्यंशेन तत्र प्रथमया भाव्यम्। यदा तु वासुदेवे भगवती अयं कृष्ण शब्दः नियतलिंगकः तदा तु अस्मात् कृष्ण शब्दात् किं भवति? प्रातिपदिकार्थे प्रथमा। अतएव अत्र लिखति, किं लिखति? पश्यतु। यद्यपि नील रूपवत् परो अयम् अनियतलिंगः तथापि वासुदेवे भगवती नियतलिंगेवेति भावः। अर्थात किमस्ति? यद्यपि किमस्ति? यद्यपि नील रूपवत् परः अयम् अनियतलिंगः। अयम् नाम अयम् कृष्ण शब्दः नील रूपवत् परः। अस्य विवरणं किमस्ति? नीलम रूपम यत् तत् नील रूपम।
नीलंच यद रूपम तत् नील रूपम। आ नील रूपम अस्य अस्तिति नील रूपवत् द्रव्यम। आ नील रूपवतः परः बोधकः नील रूपवत् परः। अर्थात नील रूपवतः द्रव्यस्य परः बोधकः यदा कृष्ण शब्दः तदा अनियत लिंगः अस्ति यद्यपि तथापि वासुदेवे भगवती अर्थात वसुदेवस्य अपत्ये भगवती कृष्णे यदा कृष्ण शब्दः प्रयुज्यते तदा तु अयं कृष्ण शब्दः नियत लिंगकः एव। अतः नियत लिंगकत्वात् अत्र प्रातिपदिकार्थ मात्रे प्रथमा इत्यस्य उदाहरणं भवति। अर्थात यह कृष्ण शब्दः उदाहरणत्वेन अस्माभिः दत्तः स शब्दः नील रूपवतः द्रव्यस्य बोधकः नास्ति, अपितु भगवतः वासुदेवस्य बोधकः कृष्ण शब्दः स च कृष्ण शब्दः नियत लिंगकः। अतः तत्र लिंगमपि प्रातिपदिकार्थः लिंगमपि नियतोपस्थितिकम्। अतः लिंगस्यापि नियतोपस्थितिकत्वात् तत्र प्रातिपदिकार्थ मात्रे प्रथमा इत्यंशेन तत्र प्रथमा भवितुमर्हति। अत्र किंचित् कोशं पश्यामः। किमर्थं कोशं पश्यामः? अस्माकं मनसि काचित् जिज्ञासा संजाता। पश्यतु, ग्रन्थः भवद्भिः अवगतः। अत्र कृष्ण शब्दः भगवती वासुदेवे नियत लिंगः। अतः उदाहरण यदा द्रव्यपरः कृष्ण शब्दः तादृश रूप विशिष्टं द्रव्यं वदति तदा अनियत लिंगः। अतः प्रातिपदिकार्थ मात्रे प्रथमा इत्यस्य उदाहरणं न भवति। एतेषां शुक्लादि शब्दानां कृष्णादि शब्दानां चतुर्धा प्रयोगः अस्माभिः कोशबलेन दृष्टः। किमर्थम् अहं वदामि? अत्र कश्चन क्लेशः अस्ति। भवता यद्यपि नील रूपवत् परः अयं कृष्ण शब्दः इत्यस्य विवरणं कथं क्रियते अस्माभिः? नीलञ्च यद रूपं तत् नील रूपम् इति कर्मधारय। पुनः नील रूपम् अस्ति अस्मिन् इत्यत्र मतु प्रत्ययः। नील रूपवत् द्रव्यम् आ नील रूपवतः परः बोधकः इति नील रूपवत् परः। एवं अत्र समासः। अयं तु निश्चितः यदा भगवती कृष्णे कृष्ण शब्दः तदा नियत लिंगः। यदा द्रव्यं ब्रूते तदा द्रव्यं यल्लिंग विशिष्टं तल्लिंग विशिष्टमेव अर्थं ब्रुवाणः नीलादि शब्दः तथा तथा भवति। यथा कृष्णा साटिका कृष्णं फलं कृष्णः पुरुषः। किंतु यदा गुणमात्रमेव ब्रूते तदा तु नित्य पुल्लिंगः। यथा कोशे एकं वचनमस्ति गुणे शुक्लादयः पुंसि गुणी लिंगास्तु तदवति। अत्र कृष्ण शब्दस्य बहुधा प्रयोगः इदानीं प्राप्तः। एकत्र भगवती वासुदेवे प्रयोगः सप्रयोगः दृष्टः भवद्भिः नित्य पुल्लिंगः। यदा द्रव्य प्रयोगः तदा सर्वाणि लिंगानि भवन्ति। यदा तस्य कुत्र प्रयोगः तत्र गुणमात्रे प्रयोगः तदा नियत लिंगकत्वं पुंसीव प्रयोगः। किंतु प्रकृते किं भवति? पश्यतु इदानीं नीलञ्च यद रूपम्। उदाहरणानि सर्वाणि एकदा अहं वदामि। यथा पूज्यः कृष्णः अर्थात भगवान। द्रव्ये कथं प्रयोगः? कृष्णा साटिका कृष्णं फलम्। गुणे कथं प्रयोगः? यत्र नित्य पुल्लिंगता घटस्य शुक्लः। अतः अत्र नित्य पुंस्त्वं गुणमात्रं ब्रूते शुक्ल शब्दः नील शब्दः। किंतु नीलञ्च यद रूपम् कृष्णञ्च यद रूपम् अत्र किम लिंगम भवेत्? यतो हि नीलञ्च यद रूपम् इति कर्मधारय समासे तत्र नील शब्दः गुणमात्रं ब्रूते गुणीनं द्रव्यं नैव ब्रूते। तर्हि कथम अत्र यदि गुणमात्रं ब्रूते तर्हि अत्रापि पुंस्त्वेन भाव्यं कथं नपुंसकत्वम् इति उच्यते। यतो हि नीलञ्च यद रूपम् अर्थात रूपम नाम गुणम ब्रूते कः? अत्र नील शब्दः।
यदि अत्र नीलमिति नपुंसकत्वेन उच्यते तदा तु कोशात् विरोधः भवति। कोशः भवति गुणे शुक्लादयः पुंसि, अत्र तु नपुंसकत्वं दृश्यते अस्माभिः। तदा तत्रैव रामाश्रमी टीकायां लिखितम्। तत्र गुणे शुक्लादयः पुंसि इत्यस्य अभिप्रायः अस्ति यदा विशेष्यत्वेन प्रयोगः तदा नित्य पुलिंगता। यथा पटस्य शुक्लः घटस्य नीलः, तत्र नीलः गुणः तत्र क्वचित् विशेषणं नास्ति। तदा अत्र पुंस्त्वं यदा गुणमात्रवाचकमपि शुक्लादिपदं विशेषण परतया प्रयुज्यते तदा तु तत्र लिंगम तथा तथा भवति। अतः शुक्लो वर्णः शुक्लम रूपम इति दृश्यते। यथा न्याय सिद्धांत मुक्तावल्यां शुक्लो वर्णः इति उच्यते। अत्र किम् उच्यते अस्माभिः नीलं च यद् रूपम्। तर्हि गुणे शुक्लादयः पुंसि इत्यस्य तु अयम् अर्थः यदा विशेष्य परतया गुणमात्रं बोधयन्ति शुक्लादि पदानि तदा तु पुलिंगानि भवन्ति। यदा विशेषण परतया एतेषां प्रयोगः तदा एतेषामपि लिंगं भिन्नं भिन्नं भवति। अयं विषयः तत्रैव अमरकोशे टीकायां रामाश्रमी टीकायां तत्र उक्तम्। तत्र सामान्येन पुंसकम् इत्यनेन तत्रैव बाधः अस्य भवति यत्र विशेष्य परतया शुक्लादि शब्दानां प्रयोगः। अतएव यदि गुणमात्र परमपि शुक्लादि पदं विशेषण परतया प्रयुज्यते विशेषणत्वेन प्रयुज्यते तदा तु विशेष्यं यथा अस्ति तथा तस्य लिंगम्। अतएव शुक्लो वर्णः शुक्लम रूपम एवं प्रकारेण तत्र प्रयोगः जायते। अतः यदस्माभिः विवरणं कृतं नीलं च यद् रूपं तत् नीलरूपम्। नीलरूपम् अस्ति अस्मिन् इति नीलरूपवत् द्रव्यम्। नीलरूपवतः द्रव्यस्य परः बोधकः इति नीलरूपवत् परः। अर्थात् नीलरूप विशिष्टस्य द्रव्यस्य यदा बोधकः कृष्ण शब्दः तदा अयं शब्दः अनियतलिङ्गः तदा प्रातिपदिकार्थमात्रे प्रथमा इत्यस्य उदाहरणं भवितुं नार्हति। किन्तु यदा अयमेव शब्दः भगवती वासुदेवे प्रयुज्यते तदा तु नियमेन पुलिंगः। अतः अत्र लिंगं नियतोपस्थितिकं नियतोपस्थितिकत्वात् लिंगमपि प्रातिपदिकार्थः। अतः कृष्ण प्रातिपदिकात् प्रातिपदिकार्थमात्रे इत्यंशेन प्रथमायां जातायां कृष्णः इति उदाहरणं प्रातिपदिकार्थमात्रस्य भवत्येव। पुनरपि श्रीः इति उदाहरणं दत्तं। तस्मिन् उदाहरणे संदेहः नास्ति। श्री शब्दः नित्यमेव स्त्रीत्वं ब्रूते। अतः तत्र स्त्रीत्वं नियतोपस्थितिकम्। अतः तत्र काचित् न शंका कृता मनोरमायां नैव तत्र समाधानं दत्तं। किन्तु एकम् अन्यदपि उदाहरणम् आगतं ज्ञानमिति। ज्ञानमिति उदाहरणं कथं भवति? ज्ञान शब्दोपि अन्यतलिङ्गः। यथा ज्ञानम् इति नपुंसकम् अस्ति तथैव ज्ञान कस्यचित् नाम नाम तदा तत्र ज्ञानः इति प्रयोगः। अथवा करणाधिकरणयोश्च इति सूत्रेण अधिकरणे करणे वा ल्युट् प्रत्ययः क्रियते तदा ज्ञान शब्दस्यापि पुंस्त्वं। कुतः? ज्ञायते अस्मिन् आत्मनि इति ज्ञानः आत्मा। अयमपि प्रयोगः कर्तुं शक्यते। यदा अधिकरणे ल्युट् अधिकरणञ्च पुंस्त्व विशिष्टम् आत्मादि पदार्थः यदि पुंस्त्व विशिष्टः भवति तम अर्थं मनसि कृत्य यदा ल्युट् प्रत्ययः क्रियते तदा ज्ञान आत्मा अत्र पुंस्त्वमपि भवति। अतः ज्ञान शब्दोपि नियतलिङ्गकः नास्ति। ज्ञानम् इत्यत्र यदा भावे ल्युट् प्रत्ययः तदा नपुंसकम्। यदा करणाधिकरणयोश्च इत्यनेन अधिकरणे ल्युट् प्रत्ययः अधिकरणञ्च आत्मा तदा ज्ञायते अस्मिन् इति ज्ञान आत्मा इत्यादयः प्रयोगाः अपि साधवः भवितुमर्हन्ति। अतः कथं ज्ञानमिति प्रातिपदिकार्थमात्रे इत्यस्य उदाहरणं दीक्षितेन दत्तं कौमुद्यां दत्तम् इति शंका। तत्समाधाने इदानीं भक्ति दीक्षितः स वदति भो अत्रापि कश्चन अभिप्रायः अस्ति। तत्र एकं सूत्रमस्ति ल्युट् च।
तस्मिन् सूत्रे नपुंसके भावे अक्तः इति सूत्रात् नपुंसके भावे इति अनुवर्तते। एवंच नपुंसके भावे ल्यूढ भवति इत्यर्थः। यदा भावे ल्यूट् प्रत्ययः तदा नित्यं तत्र नपुंसकत्व रूपं लिंगमेव वदति। अतः ज्ञान शब्दः भावल्यूढन्तः, अतः अयं नियतलिंगकः अत्र नपुंसकत्वमेव नियमेन वदति। अतएव भावल्यूढन्तः ज्ञान शब्दः अस्माभिः उदाहरणत्वेन कौमुद्यां प्रदत्तः। अतः अत्र प्रातिपदिकार्थ मात्रे प्रथमा इत्यस्य ज्ञानमिति उदाहरणं सम्यगेव। यदि भवता करणाधिकरणयोश्च इत्यादि सूत्रैः तत्र करणे अधिकरणे वा ल्यूट् प्रत्ययः क्रियते तदा तु लिंग मात्रे प्रथमा इत्यंशेन तत्र प्रथमा वक्तव्या। प्रकृते ग्रन्थे प्रकृते उदाहरणे अत्र ल्यूट् प्रत्ययः तत्र ल्यूट् च इति सूत्रेण विहितः। अस्मिन् च सूत्रे नपुंसके भावे इति अनुवर्तते। अतः नियमेन नपुंसक रूपे अर्थे विवक्षिते अयं ल्यूट् प्रत्ययः जायते। अतः भावल्यूढन्तः अयं ज्ञान शब्दः भवति प्रातिपदिकार्थ मात्रे प्रथमा इत्यंशस्य उदाहरणम्। हेलो समय जाता है विजेंद्र महोदय। हाँ बिल्कुल समय जाता है। हेलो हाँ बिल्कुल गुरु जी कर दिया महोदय। बिल्कुल गुरु जी आ रही है आवाज महोदय जी, आ रही है आवाज गुरु जी। हेलो आवाज बढ़िया आ रही है आवाज। हाँ विजेंद्र जी। जी गुरु जी बंद कर दिया। हाँ हाँ हेलो हेलो हाँ जी अब यही रोकते हैं। हाँ रोक दिया गुरु जी मैंने। हाँ ठीक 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 समय हो गया गुरु जी। समय हो गया रोक दिया।